दशकं 51 अगासुरनिग्रहः वनभोजनं च। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिप्रगेतरां समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशजेमनैः विनिर्यस्तस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजः महर्षयपुलकधरैकलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरो न्यरुणदगाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारका किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्व तत्तनौ पशुपकुले सवाचके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वद् उपगमार्थमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन नतुरतो जगुःसुराः सविस्मयै कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणा दशाम् उपेयुषि स्वकैर्भवान् तनुत भोजनोत्सवं विषाणिकामपि मुरलीं नितम्बके निवेशयन् कबलधरकराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजितत्रिदशगणैर्मुदानुतः सुखासनं त्विह तव गोपमण्डले मखासनात् प्रियमिव देवमण्डले इति स्तुतिस्त्रिदशवरैर्जगत्पते मरुत्पुरीनिलयगदात् प्रपाहि मां श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।